ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಈ ಯೋಗವು ಸಂವತ್ಸರದಲ್ಲಿ ಒಮ್ಮೆ ಮಾತ್ರ ಬರುತ್ತದೆ ಮತ್ತು ಆ ಯೋಗಗಳು ಚೈತ್ರ ಕೃಷ್ಣ ಶನಿವಾರದ ಈ ದಿನ ಬಂದಿವೆ. ಆ ಯೋಗ ಸಿದ್ಧಿಯೋಗ ಮತ್ತು ಸಾಧ್ಯಯೋಗ. ಇಷ್ಟೇ ಅಲ್ಲದೆ ಇವತ್ತು ಉತ್ತರಾಷಾಢ ನಕ್ಷತ್ರವು ಇದೆ. ಈ ದಿನ ನಾವು ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ 3 ಹೊತ್ತು ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಆನಂದ, ಸಂಪತ್ತು ಮತ್ತು ಗೆಲುವು ಲಭಿಸುತ್ತದೆ. ಸಕಲ ಕಾರ್ಯಸಿದ್ಧಿಯಾಗುತ್ತದೆ. ದಟ್ಟ ದರಿದ್ರತೆಯೂ ಕೂಡ ದೂರವಾಗುತ್ತದೆ. ದುಷ್ಟಶಕ್ತಿಗಳು ನಾಶವಾಗುತ್ತವೆ. ಧಾನ್ಯಗಳ ಕೊರತೆ ಉಂಟಾಗುವುದಿಲ್ಲ ಮತ್ತು ಮನದಾಸೆಗಳು ಈಡೇರುತ್ತವೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಹೃದಯದ ದೌರ್ಬಲ್ಯವನ್ನು ಬರದೇ ಇರುವ ಹಾಗೆ ನೋಡಿಕೊಳ್ಳಲು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. 2 ಮುಷ್ಟಿ ಕೊತ್ತಂಬರಿ ಬೀಜವನ್ನು ಪುಡಿ ಮಾಡಿಕೊಳ್ಳಿ. ನಂತರ ಇದಕ್ಕೆ ಸಮ ಪ್ರಮಾಣದಲ್ಲಿ ಕಲ್ಲು ಸಕ್ಕರೆಯ ಪುಡಿಯನ್ನು ಹಾಕಿ ಒಂದು ಡಬ್ಬದಲ್ಲಿ ಸ್ಟೋರ್ ಮಾಡಿ ಇಟ್ಟುಕೊಳ್ಳಿ. ಈ ಚೂರ್ಣವನ್ನು ರಾತ್ರಿ ಮಲಗುವ ಮುಂಚೆ ಸೇವಿಸಿ. 1 ಅಥವಾ ಅರ್ಧ ಚಮಚ ಚೂರ್ಣವನ್ನು ಪ್ರತಿದಿನ ಅಥವಾ ವಾರಕ್ಕೆ 1 ಅಥವಾ 2 ಬಾರಿ ಸೇವಿಸಿದರೆ ಹೃದಯ ದೌರ್ಬಲ್ಯ ಉಂಟಾಗುವುದಿಲ್ಲ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ವಿಷ್ಣವೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಗಜೇಂದ್ರ ರಕ್ಷಾ ತ್ವರಿತಂ ಭವಂತಂ ಗ್ರಾಹೈರಿವಾಹಂ ವಿಷಯೈರ್ವಿಕೃಷ್ಟಃ ಅಪಾರ ವಿಜ್ಞಾನ ದಯಾನುಭಾವಮಾಪ್ತಂ ಸತಾಮಷ್ಟಭುಜಂ ಪ್ರಪದ್ಯೆ. ಗಜೇಂದ್ರ ರಕ್ಷಾ ತ್ವರಿತಂ ಭವಂತಂ ಗ್ರಾಹೈರಿವಾಹಂ ವಿಷಯೈರ್ವಿಕೃಷ್ಟಃ ಅಪಾರ ವಿಜ್ಞಾನ ದಯಾನುಭಾವಮಾಪ್ತಂ ಸತಾಮಷ್ಟಭುಜಂ ಪ್ರಪದ್ಯೆ. ಗಜೇಂದ್ರ ರಕ್ಷಾ ತ್ವರಿತಂ ಭವಂತಂ ಗ್ರಾಹೈರಿವಾಹಂ ವಿಷಯೈರ್ವಿಕೃಷ್ಟಃ ಅಪಾರ ವಿಜ್ಞಾನ ದಯಾನುಭಾವಮಾಪ್ತಂ ಸತಾಮಷ್ಟಭುಜಂ ಪ್ರಪದ್ಯೆ. ಗಜೇಂದ್ರ ರಕ್ಷಾ ತ್ವರಿತಂ ಭವಂತಂ ಗ್ರಾಹೈರಿವಾಹಂ ವಿಷಯೈರ್ವಿಕೃಷ್ಟಃ ಅಪಾರ ವಿಜ್ಞಾನ ದಯಾನುಭಾವಮಾಪ್ತಂ ಸತಾಮಷ್ಟಭುಜಂ ಪ್ರಪದ್ಯೆ. ಗಜೇಂದ್ರ ರಕ್ಷಾ ತ್ವರಿತಂ ಭವಂತಂ ಗ್ರಾಹೈರಿವಾಹಂ ವಿಷಯೈರ್ವಿಕೃಷ್ಟಃ ಅಪಾರ ವಿಜ್ಞಾನ ದಯಾನುಭಾವಮಾಪ್ತಂ ಸತಾಮಷ್ಟಭುಜಂ ಪ್ರಪದ್ಯೆ. ಗಜೇಂದ್ರ ರಕ್ಷಾ ತ್ವರಿತಂ ಭವಂತಂ ಗ್ರಾಹೈರಿವಾಹಂ ವಿಷಯೈರ್ವಿಕೃಷ್ಟಃ ಅಪಾರ ವಿಜ್ಞಾನ ದಯಾನುಭಾವಮಾಪ್ತಂ ಸತಾಮಷ್ಟಭುಜಂ ಪ್ರಪದ್ಯೆ. ಗಜೇಂದ್ರ ರಕ್ಷಾ ತ್ವರಿತಂ ಭವಂತಂ ಗ್ರಾಹೈರಿವಾಹಂ ವಿಷಯೈರ್ವಿಕೃಷ್ಟಃ ಅಪಾರ ವಿಜ್ಞಾನ ದಯಾನುಭಾವಮಾಪ್ತಂ ಸತಾಮಷ್ಟಭುಜಂ ಪ್ರಪದ್ಯೆ. ಗಜೇಂದ್ರ ರಕ್ಷಾ ತ್ವರಿತಂ ಭವಂತಂ ಗ್ರಾಹೈರಿವಾಹಂ ವಿಷಯೈರ್ವಿಕೃಷ್ಟಃ ಅಪಾರ ವಿಜ್ಞಾನ ದಯಾನುಭಾವಮಾಪ್ತಂ ಸತಾಮಷ್ಟಭುಜಂ ಪ್ರಪದ್ಯೆ. गजेन्द्ररक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः। अपारविज्ञानदयानुभावमाप्तं सतामष्टभुजं प्रपद्ये। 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 गजेन्द्ररक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः। अपारविज्ञानदयानुभावमाप्तं सतामष्टभुजं प्रपद्ये।